हरिः ओम्। नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 13 दिनम्। जस्ट ए नोट बिफोर आई स्टार्ट, मया तत्र फीडबैक फॉर्म एकं तत्र प्रेषितमासीत्। सो दोस् हू हैव नॉट completed the feedback form, please fill it them. I meant to go through few of your responses. I will review them after some time. But if you have not done the feedback, please complete it. It just takes few minutes. And if you are watching it on YouTube, you will have the feedback link on the description. अस्तु, वयम् आरभामहे। तर्हि अत्र पश्यामः चेत् तत्र इदानीम् अस्माकं कार्यं किम् अस्ति? केषां वर्णानां मितः सावर्ण्यं भवति इति अस्माभिः ज्ञातव्यं। तदत्र वयम् एकवारं पश्यामः। अत्र उपरि स्थानानि सन्ति। कण्ठः, तालु, मूर्धा, दन्ताः, ओष्ठौ, कण्ठतालु, कण्ठोष्ठौ, कण्ठतालु, कण्ठोष्ठं, दन्तोष्ठं। पुनः अत्र पार्श्वे प्रयत्नः, अभ्यन्तराः सन्ति। स्पृष्टः, इषस्पृष्टः एवं संवृत्तपर्यन्तम्। अत्र अनयोः यत्र स्थानं समानं, प्रयत्नः समानः, तेषां वर्णानां मितः सावर्ण्यं भवति। अतः कण्ठे उच्चार्यमाणाः वर्णाः ये सन्ति तेषु स्पृष्टाः सर्वे वर्णाः सवर्णाः भवन्ति परस्परम्। अत्र क ख ग ग ङ, अत्र कवर्ग्याः सर्वे अपि परस्परं सवर्णाः। तद्वतेव तालुस्थाने स्पृष्टाः के सन्ति? चवर्ग्याः। अत्र चवर्ग्याः अपि परस्परं सवर्णाः भवन्ति। पुनः मूर्ध्नि उच्चार्यमाणाः वर्गीयव्यञ्जनानि कानि सन्ति? टवर्ग्याः। तेषां मध्ये अपि सवर्णता भवति। पुनः दन्त्याः अपि सवर्णाः भवन्ति परस्परं। पुनः ओष्ट्याः अपि सवर्णाः भवन्ति परस्परं। So all individual vargiya vyanjanas, they are savarnas within themselves. All 5 are savarnas within themselves. इदानीं पश्यामः, तत्र पञ्चमः वर्णः यः अस्ति, ङकारः, ञकारः, णकारः, नकारः, मकारः। तत्र ङकारस्य प्रयत्नः, इदानीं ङकार ककार अनयोः सवर्णता कथं भवति इति पश्यामः। अत्र ककारस्य तथा ङकारस्य च व्युत्पत्तिस्थानं कण्ठः, परन्तु ङकारस्य अन्यदपि स्थानं वर्तते, नासिका। अतः ङकारस्य नासिका अस्ति, तथा कण्ठः अपि अस्ति, परन्तु ककारस्य कण्ठः एव एकः एव कण्ठः एव तत्र एकं स्थानं भवति। अस्माभिः पूर्वं दृष्टम्, इकार एकारयोः मध्ये सवर्णता न भवति, यतः इकारस्य एकमेव स्थानं, परन्तु एकारस्य स्थानद्वयं भवति, कण्ठतालु इति। परन्तु इकारस्य तालु इति एकमेव स्थानम्। अत्र यदि यावन्ति वा स्थानानि भवन्तु, तावन्ति सर्वाणि अपि समानानि भवन्ति चेदेव तत्र सवर्णसंज्ञा भवति इति ज्ञातम्। अत्र ङकारस्य स्थानद्वयं, कण्ठः, नासिका इति, ककारस्य एकमेव स्थानं कण्ठः। तर्हि कथं तत्र सवर्णसंज्ञा भवति चेत्, अत्र सूत्रम् एकवारं द्रष्टव्यम्। तुल्यास्य प्रयत्नम् इत्यत्र स्थान इत्यस्मिन् अर्थे कः शब्दः प्रयुक्तः अस्ति? आस्य इति शब्दः प्रयुक्तः अस्ति। इत्युक्ते आस्ये विद्यमानं स्थानं ययोः वर्णयोः समानं भवति, तयोः वर्णयोः सावर्ण्यं भवति। स्थानम् अत्र आस्ये विद्यमानं स्थानमेव स्वीक्रियते।
आस्यात् बहिः विद्यमानं स्थानम् अत्र नासिका इति बहिः विद्यमानं स्थानं तन्न अत्र गृह्यते। अत्र यद्यपि नकारस्य स्थानद्वयं भवति नासिका कण्ठः इति, नासिका इति आस्यस्थानं नास्ति, कण्ठः एव आस्यस्थानम्, अतः कण्ठः एव गृह्यते। अतः नकारस्य कण्ठः ककारस्य कण्ठः द्वयोः स्थानं समानं, द्वयोः सृष्टः इति प्रयत्नः, अतः द्वयोः सावर्ण्यं भवति। तद्वदेव अन्यत्रापि ञकारस्य णकारस्य नकारस्य मकारस्य अत्रैव नास्ति। य व ल तेषामपि अनुनासिकवर्णाः भवन्ति। य य इति तत्रापि द्वयोः मध्ये नासिका अपि एकम् अधिकं स्थानं भवति, परन्तु नासिकायाः ग्रहणम् अत्र न भवति। अत्र नासिका इति आस्यस्थानं न भवति, अतः यकारस्य कृते द्वयोः यकारयोः अपि तालु इति एकमेव स्थानम्, एकमेव आस्यं स्थानं, तथा ईषत् स्पृष्टः इति आभ्यन्तरप्रयत्नः, अतः द्वयोः मध्ये तत्र सवर्णसंज्ञा भवति। पुनः तत्र ल ळ इत्यत्र अनयोः मध्ये सवर्णसंज्ञा भवति, पुनः व व इत्यत्रापि सवर्णसंज्ञा भवति। रेफस्य सवर्णवर्णः कोऽपि न भवति। तद्वदेव ईषद्विवृतः इत्यत्रापि सर्वे अपि तत्र भवन्ति, परन्तु तेषां पुनः सवर्णाः वर्णाः न भवन्ति केऽपि। पुनः विवृतः इत्यत्र अकारः, अत्र उपरि यः आकारः अस्ति तत्र ह्रस्व अकारं विहाय 12 भेदाः, पुनः अधः यः आकारः अस्ति तत्र ह्रस्व अकारस्य 6 भेदाः, आहत्य 18 भेदाः। तत्र तेषां मध्ये परस्परं सवर्णसंज्ञा भवति। पुनः इकारस्य 18 भेदाः, तेषां मध्ये सवर्णसंज्ञा, पुनः ऋकार लकारयोः मध्ये सवर्णसंज्ञा, पुनः ऋकारस्य 18 लकारस्य 12 आहत्य 30 वर्णानां मध्ये परस्परसवर्णसंज्ञा भवति। पुनः उकारस्य 18 भेदानां मध्ये सवर्णसंज्ञा, पुनः एकारस्य 12 तेषां मध्ये सवर्णसंज्ञा, तद्वदेव ऐकार ओकार औकाराणामपि तद्वदेव भवति। तत्र त्रयः अपवादाः सन्ति इति वयं दृष्टवन्तः। तत्र एकार ऐकारयोः सवर्णसंज्ञा मितः न भवति, पुनः ऋकार लकारयोः मितः सवर्णसंज्ञा भवति, अकार आकारयोः मध्ये अकार आकार पुनः प्लुताकार तेषां मध्ये पुनः सवर्णसंज्ञा भवति इति त्रयः अपवादाः। अस्तु, अत्र एतावता तत्र तुल्यास्य प्रयत्नं सवर्णम् इत्यस्य व्याख्या समाप्ता। एका सन्देहः अस्ति, ऋकार लकार मध्ये सवर्णता अस्ति वा न वा? अस्ति, किन्तु तेषां स्थानं तु भिन्नः अस्ति खलु? अतः एव अत्र अपवादः उच्यते। तर्हि कथं सवर्णता भवति? तदेव तत्र शास्त्रे प्रक्रियायां तत्र तेषां तयोः मध्ये सवर्णता स्वीकरणीया भवति, नो चेत् तत्र प्रक्रियायां क्लिष्टता भवति, अतः तत्र अपवादत्वेन अत्र वार्तिकम् उक्तम्। So it's actually an exception. It's an exception. Taken. Yes, it's an exception. Okay. All three are exceptions. Yeah. Okay. And this is all accepted by the Shastras, so that our further prakriya is followed properly. Okay. Correct, yes. Thank you, sir. Hari Om. Namaste, sir. Namaste. Laukika Sanskrite only vivritakarah vayam upayogam kurmah khelu. In the Laukika Samskrita? Laukika Samskrite
विवृद्ध अकारः एव वयम् उपयोगं कुर्मः. नो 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 संवृताकारः लौकिकसंस्कृते. आम् आम् शास्त्रे एव विवृतः आकारः, लोके सर्वत्र संवृतः आकारः. तत्र भिन्नं भवति खलु. तदेव सावर्ण्यं भवति. अतः एव तत्र अपवादः उच्यते. शास्त्रे सर्वत्र अकारः विवृतः इति अपवादः. तेन किं भवति, तत्र सावर्ण्यं भवति. शास्त्रे अत्र सावर्ण्यं भवति, परन्तु शास्त्रात् बहिः लोके द्वयोः भिन्नः प्रयत्नः. अत्र दीर्घ आकारस्य विवृतः प्रयत्नः, ह्रस्व आकारस्य संवृतः प्रयत्नः. व्याकरणे सर्वत्र विवृतः एव. आम् शास्त्रे सर्वत्र विवृतः एव. भवान् धन्यवादः. अस्तु. That chart you had put, no? Why kha and kha are coming side by side, not one below the other? Oh, special significance? No, there is no significance. It's a typing issue. Yeah, I understand. It's a typing problem. I thought there was there must be some other upward or something for that. No, nothing. Okay, thank you. All you see is all the letters which are in the same box, they are all savarnas to each other. That's the only thing. There is nothing like a vertically or horizontal written. There is nothing, no significance there. All right. अद्य अहं सूत्रद्वयं समापयितुम् इष्टवान्, परन्तु एतत् सूत्रं मुख्यम् इति कारणेन किञ्चित् अधिकं समयं दत्तवान्. अत्र विषयः कः इत्युक्ते, अत्र प्रथमे प्रकरणे संज्ञापरिभाषाप्रकरणे यद्यपि बहवः अंशाः अस्माभिः विस्तरेण पठिष्यन्ते, तथापि अयम् अंशः, अयं विषयः मुख्यः भवति. सवर्ण केषां वर्णानां कानि उत्पत्तिस्थानानि, पुनः के प्रयत्नाः, पुनः केषां वर्णानां मध्ये सवर्णता भवति, तज्ज्ञानम् अत्यावश्यकं भवति इति कारणेन किञ्चित् विस्तरेण वयं पश्यामः. यदि एतत् पुनः इतोपि एकं सूत्रं भवति, अनुदितसवर्णस्य च प्रत्ययः इति एकं सूत्रम्. अत्र सूत्रद्वयम् अस्मिन् प्रकरणे मुख्यं भवति. प्रथमं तुल्यस्य प्रयत्नं सवर्णम्, अनुदित सवर्णस्य च प्रत्ययः इति द्वितीयं सूत्रम्. एतत् सूत्रद्वयमपि मुख्यं भवति. अत्र पञ्चमवर्णस्य नासिका च इति उत्पत्तिस्थानं भवति, परन्तु कथं सावर्ण्यं भवति? तदेव अत्र स्थानं समानं भवेत्, परन्तु अत्र किं स्थानं, कीदृशं स्थानं, आस्यं स्थानम्. आस्यं स्थानं तु मुखे विद्यमानं स्थानं समानं भवति चेत् सवर्णता भवति. नासिका स्थानं तु मुखात् बहिः अस्ति, अतः नासिका स्थानं न परिगण्यते. अतः नकारस्य अनेन सूत्रेण नकारस्य एकमेव स्थानं, कण्ठः इति एकमेव स्थानम्, अतः ककारेण सह सवर्णः भवति. अस्तु. So the same thing applies even for all the Ashtadasha Bheda of Ani, Uru and Dvadasha Bheda, no? Anunasika, because the Nasika is not taken into account, they are all Savarnas, yes. Considered Savarna. Yeah, that's why I mentioned when you say Ikara, it is all Ashtadasha Bhedas will be covered here. And when you say Akara, all Ashtadasha Bhedas of Akara, they are all so Savarnas each other. Because Nasika is outside of the correct. Yes. Okay. अस्तु धन्यवादः. वयम् अग्रिमकक्षायां मिलिष्यामः.